नमस्ते प्रिय श्रोतारः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। हैदराबाद नगरे प्रवर्तमानस्य ताज बंजारा इति पञ्चनक्षत्र होटेल् समुच्चयस्य प्रवर्तनं हैदराबाद महानगरसभा भागिकरूपेण निरुन्धति स्म। अतीतवर्षद्वयात् परं 1.3 प्रासादकरः ताज होटेल् अधिकृतैः न दत्तः। पुनः पुनः स्मारयित्वापि अवगणिताश्च। किन्तु महानगरसभायाः अन्वादेशात् आगामिनि दिने एव करं दत्त्वा अधिकारिणः प्रश्नपरिहारः कृतश्च। प्रयागसंगमे आरब्धस्य कुम्भमेलायाः परिसमाप्तिः अस्ति। प्रयागसंगमे इतः परं स्नानं कृतानां जनानां संख्या 65 कोटि अधिकाः इति अधिकृताः न्यवेदयन्। धन्यवादः।